ओम ब्रह्माणि ते ब्रह्मणा च दयामि सोमस्ता राजामृतेनान्वष्टामोर्वरियो वर्णस्ते कृणोत्यन्तं तां देवमन्तं कवचाय ओम विश्वदक्कं सुरत विश्वदो मुखो विश्वदो बाहुत विश्वदस्माद संबाहु भ्यां नमः संवत्सरेभ्यः वा भूमि जनयन्ते वेक नमो बिल्मिने च कवचिने च नमो पर्मिणे च परोधिने च नमः श्रुताय च सतसेनाय च नमो दुन्दुभ्याय च हनन्याय च भगवते शाम्बसदा शिवाय नमः ओम हरिः ओम भगवते शाम्बसदा शिवाय नमः हे प्रियाणां त्वा प्रियपदे गुंहवामहे निधेनात्वा निधिपदे गुंहवामहे पशो मम आहमजानि गर्वधमा तमजासि गर्वधम्मा गायत्री त्रिषु जगत्यानुष्टुभङ्गाजः बृहत्युष्णिः गगप्सोचेभिः संयन्तद्वाद्विपदाजाश्च तत्पदास्त्रिपदाजाश्च कडपदाः विसन्दाजाश्च ससन्दाः शोचेभिः संयन्तद्वा सहस्तोमाः सहछन्दस आवृतः सह प्रमालिकयोः सप्तदेव्याः पूर्वेषां पन्थामनुदृशधीरा अन्बालेभिरेर्द्यो नरस्मिन् जज्जागतो दूरमुदयति दैवन्ततु शुत च तथैवैते दूरङ्गमञ्ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपशो मनीखिणो जग्ने कृणवन्ति विदधे कुधीराः जतपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपशो मनीखिणो जग्ने कृणवन्ति विदधे कुधीराः